दशमस्कन्धः अतेकोनचत्वारिंशोऽध्यायः 39th chapter from sloka 19. गोप्य ऊचुः अहो विधातः तव न क्वचिद्दया संयोज्य मैत्र्या प्रणयेन देहिनः तांश्च कृतार्थान् वियुनक्ष्य पार्थकम् विक्रीडितं ते अर्भकचेष्टितं यथा यस्त्वं प्रदर्श्यासि तकुन्तलावृतम् मुकुन्दवक्त्रं सुकपोलमुन्नसम् शोकापनोदस्मितलेश सुन्दरम् करोषि पारोक्ष्यम् असाधु ते कृतम् क्रूरस्त्वमक्रूरसमाख्यया स्मनः चक्षुर्हि दत्तं हरसे वदाख्यवत् येनैकदेशे अखिल सर्गसौष्ठवम् त्वदीयमद्राक्ष्मवयं मधुत्विषः नन्दसूनुः क्षणभङ्गसौहृदः समीक्षतेन स्वकृतातुरावत विहाय गेहान् स्वजनान् सुतान् पतीन् तद्धास्य मद्धोपगतानवः प्रियः संप्रभाता रजनीयमाशिषः
पुरयोषितां ध्रुवम् या सम्प्रविष्टस्य मुखं व्रजस्पतेः हास्यन्ति अपाङ्गोत्कलितस्मितासवम् सुखं प्रभाकारजनीयमाशिषः सत्यावबोधोपयोगितां ध्रुवम् या सम्प्रविष्टस्य मुखं रजस्पतेः हास्यन्ति अपाङ्गोत्कलितस्मितासवम् सा मुकुन्दो मधुमञ्जुभाषितैः विहितचित्तः परवान् मनस्यपि कथं पुनर्नः प्रतियास्यते बलाम् राम्यासलज्जस्मितविभ्रमे भ्रमन् तासां मुकुन्दो मधुमञ्जुभाषितैः परवान् मनस्यपि कथं पुनर्नः प्रतियास्यते बलात् राम्यासलज्जस्मितविभ्रमे भ्रमन् अद्य ध्रुवं तत्र दृशो भविष्यते आशार्वभोजान्धकवृष्टिसात्वताम् महोत्सव श्रीरमणं गुणास्पदम् रक्ष्यन्ति ये चाध्वनि देवकी सुतम् अद्य ध्रुवं तत्र दृशो भविष्यते दाशारभोजान्धकवृष्टिसात्वताम् महोत्सव श्रीरमणं गुणास्पदम् रक्ष्यन्ति ये चाध्वनि देवकी सुतम् एतद्विधस्याकरुणस्य नाम भूत् अक्रूर इत्येतदतीव दारुणः योऽसौ अनाश्वास्य सुदुःखितं जनम् प्रियात् प्रियं नेष्यति पारमध्वनः करुणस्य नाम भूत् अक्रूर इत्येतदतीव दारुणः योऽसौ अनाश्वास्य सुदुःखितं जनम् प्रियात् प्रियं नेष्यति पारमध्वनः अनाद्रधीरेश समास्थितो रथम् तं मन्वमी चत्वरयन्ति दुर्मदाः गोपा अनोभिस्तविरैरुपेक्षितम् दैवं च नोद्यः प्रतिकूलमीहते अनाद्रधीरेषु समास्थितो रथम् तं मन्वमी च प्रलयन्ति दुर्मदाः
प्रतिकूलमीहते निवारयामः समुपेत्य माधवम् निवारयामः समुपेत्य माधवम् निवारयामः समुपेत्य माधवम् करिष्यन् कुलवृद्धबान्धवाः न करिष्यन् कुलवृद्धबान्धवाः किं न करिष्यन् कुलवृद्धबान्धवाः मुकुन्दसङ्गाग्निमिषार्धदुस्त्यजात् मुकुन्दसङ्गानिमिषार्धदुस्त्यजात् मुकुन्दसङ्गानिमिषार्धदुस्त्यजात् दैवेन विध्वंसितदीनचेतसा देवेन विध्वंसितदीनचेतसा देवेन विध्वंसितदीनचेतसा निवारयामस्तमुपेत्य माधवम् किं न करिष्यन् कुलवृद्धबान्धवाः मुकुन्दसङ्गानिमिषार्धदुस्त्यजात् दैवेन विध्वंसितदीनचेतसा यस्यानुरागललितस्मितवल्गुमन्त्रलीलावलोकपरिरम्भणरासगोष्ट्या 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 गीतास्मनक्षणमिव क्षणदाविनातम् नीलास्मनक्षणमिव क्षणदाविनाथम् नीलास्मनक्षणमिव क्षणदाविनाथम् कोऽप्यकथं नु अतितरेम तमो दुरन्तम् कोऽप्यकथं ननितरेम तमो दुरन्तम् कोऽप्यकथं ननितरेम तमो दुरन्तम् कोऽप्यकथं नु अतितरेम तमो दुरन्तम् कोऽप्यकथं नो अनितरेम तमो दुरन्तम् कोऽप्यकथं नो अनितरेम तमो दुरन्तम् यस्यानुरागललितस्मितवल्गुमन्त्रलीलावलोकपरिरम्भणरासगोष्ट्या नीलास्मनक्षणमिव क्षणदाविनाथम् कोऽप्यकथं नो अनितरेम तमो दुरन्तम् यो नः क्षये व्रजमनन्तसखः परीतो क्षये व्रजमनन्तसखः परीतो क्षये व्रजमनन्तसखः परीतो गोपैर्विशङ्कुररजच्छुरितालकस्रक् गोपैर्विशङ्कुररजच्छुरितालवस्त्रक गोपैर्विशङ्कुररजच्छुरितालवस्त्रक वेणुं क्वनन् स्मितकटाक्षनिरीक्षणेन वेणुं करं स्मितकटाक्षनिरीक्षणेन वेणुं करं स्मितकटाक्षनिरीक्षणेन चित्तं चिनोत्यमुमृतेनु कथं भवेम चित्तं चिनोत्यमृतेन कथं भवेम चित्तं चिनोत्यमृतेन कथं भवेम क्षये व्रजमनन्तसखः परीतो गोपैर्विशङ्कुररजच्छुरितालकस्रक वेणुं वरं स्मितकटाक्षनिरीक्षणेन चित्तं चिनोत्यमृतेन कथं भवेम श्रीशुक उवाच श्रीशुक उवाच श्रीशुक उवाच एवं ब्रुवाणाविरहातुराभृशम् एवं ब्रुवाणाविरहातुराभृशम् एवं ब्रुवाणाविरहातुराभृशम् व्रजस्त्रियः कृष्णविषक्तमानसाः स्त्रियः कृष्णविषक्तमानसाः व्रजस्त्रियः कृष्णविषक्तमानसाः विसृज्य लज्जां मृदुस्वसुस्वरम् गोविन्द दामोदर माधवेति गोविन्द दामोदर माधवेति गोविन्द दामोदर माधवेति श्रीशुक उवाच एवं ब्रुवाणाविरहातुराभृशम् व्रजस्त्रियः कृष्णविषक्तमानसाः विसृज्य लज्जां मृदुस्वसुस्वरम् गोविन्द दामोदर माधवेति नीनामेवं रुदन्तीनाम् श्रीनामेवं मृदन्तीनाम् श्रीनामेवं मृदन्तीनाम् गीते
सवितर्यथा उदिते सवितर्यथा उदिते सवितर्यथा क्रूरश्चोदयामास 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 कृतमैत्रादिकोरथम् कृतमैत्रादिकोरथम् स्त्रीणामेवं मृदन्तीनाम् उदिते सवितर्यथा अक्रूरश्चोदयामास कृतमैत्रादिकोरथम् गोपास्तम् अन्वसज्जन्त गोपास्तम् अन्वसज्जन्त गोपास्तम् अन्वसज्जन्त अन्दाध्याशकटैस्ततः नन्दाद्याशकटैस्ततः नन्दाद्याशकटैस्ततः आदायोपायनम् भूर्ये आदायोपायनं भूरि आदायोपायनं भूरि कुम्भान् घोरससम्भृतान् कुम्भान् घोरससम्भृतान् गोपास्तम् अन्वसज्जन्त नन्दाद्याशकटैस्ततः आदायोपायनं भूरि कुम्भान् घोरससम्भृतान् गोप्यश्च दयितम् कृष्णम् गोपिष्टदयितं कृष्णम् अनुव्रज्यानुरञ्जिताः अनुव्रज्यानुरञ्जिताः प्रत्यादेशम् भगवतः प्रत्यादेशं भगवतः काङ्क्षन्त्यश्चावतस्थिरे काङ्क्षन्त्यश्चावतस्थिरे गोप्यश्चदयितं कृष्णम् अनुव्रज्यानुरञ्जिताः प्रत्यादेशं भगवतः काङ्क्षन्त्यश्चावतस्थिरे तास्तथा तप्यतीवीक्ष्य तास्तथादप्यतीर्वीक्ष्य स्वप्रस्थाने दूतमः प्रस्थाने यदूत्तमः स्वप्रस्थाने यदूत्तमः सान्त्वयामास सप्रेमैः सान्त्वयामास सप्रेमैः आयास्य इति दौत्यकैः आयास इति दौत्यकैः तास्तथा तप्यतीर्वीक्ष्य स्वप्रस्थाने यदूत्तमः सान्त्वयामास सप्रेमैः आयास इति दौत्यकैः यावदालक्ष्यते केतुः यावदालक्ष्यते केतुः यावद्रेणुरथस्य च यावद्रेणोरथस्य च अनुप्रस्थापितात्मानः अनुप्रस्थापितात्मानः लेख्यानीवोपलक्षिताः यावदालक्ष्यते केतुः यावद्रेणोरथस्य च अनुप्रस्थापितात्मानः लेख्यानीवोपलक्षिताः निराशानिववृतुः निराशानिववृतुः गोविन्दविनिवर्तने गोविन्दविनिवर्तने शोका अहनीनिन्युः शोकाहनीनिन्युः गायन्त्यः प्रियचेष्टितम् प्रियचेष्टितम् विराजानिवृतुः गोविन्दविनिवर्तने शोकाहनीनिन्युः गायन्त्यः प्रियचेष्टितम् भगवानपि सम्प्राप्तो भगवानपि
सम्प्राप्तो रामा क्रूरयुतो नृप रामाक्रोरयुतो नृप रथेन वायुवेगेन रथेन कालिन्दीम् अघनाशिनीम् कालिन्दीम् भगवानपि सम्प्राप्तो रामाक्रोरयुतो नृपा रथेन वायुवेगेन कालिन्दीम् अघनाशिनीम् तत्रोपस्पृश्य पानीयम् तत्रोपस्पृश्य पीत्वा मृष्टम् मणिप्रभम् वृक्षषण्डमुपव्रज्य रामो रथमाविशत् तत्रोपस्पृश्य पानीयम् पीत्वामृष्टम् मणिप्रभम् वृक्षषण्डमुपव्रज्य स रामो रथमाविशत् अक्रूरस्तामुपामन्त्र्य निवेश्य च रथोपरि कालिन्द्या ह्रदमागत्य स्नानं विधिवदाचरत् अक्रूरस्तामुपामन्त्र्य निवेश्य च रथोपरि कालिन्द्या ह्रदमागत्य स्नानं विधिवदाचरत् श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द